कुसुमपासुरां जपविदोस्मरेदम्बिकाम् जपनगरे ॐ ऐं ह्रीं श्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः उद्यन्प्रचोदन्त ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ पगासौकपुन्नागासौगन्धिकलसत्कच गुरुविन्दामणिश्रेणीकनकोटीरमण्डिता ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः अष्टनीचन्द्रविभ्राजालकस्तरशोभिता मुखचन्द्रकलङ्काभाप्रपणाभिविशेषिता ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः वदनस्पदमाङ्गल्यामोदोरणचित्तिका नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं